श्री शनिदेव के 10 नाम जिनके श्रवण से मिटते हैं सारे संकट। आइए इसका 108 बार श्रवण करते हैं। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः। पूर्णस्थः पिंगलो बभ्रुः कृष्णो रौद्रान्तको यमः
शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः
शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः
शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः
शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनश्चरो मन्दः पिप्लादेन संस्तुतः